सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम नमः पाणिनि कात्यायन पतंजलिभ्यः शब्द विद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो महद्भ्यो मुनिभ्यो गुरुभ्यः नमस्कारः स्वागतम्। अद्य प्रायः मन्ये विदुरनीति शतकस्य अन्तिमा कक्ष्या स्याद् इति अहं चिन्तयामि। एतावत्पर्यन्तम् अस्माभिः नवनवति श्लोकाः पठिताः भवन्तः जानन्ति। शतकात् केवलम् एकः श्लोकः एव शेषः वर्तते। तं श्लोकं पठित्वा वयं पूर्णतः शतकं समापयामः। एतत् शतकं विदुरनीति महाग्रन्थात् उद्धृतमस्ति। भवन्तः जानन्ति, अन्ते किञ्चित् वदामि कति श्लोकाः विदुरनीति विदुरनीति पुस्तके पुस्तकरूपेण न विदुरनीतौ तत्र सन्ति। एतत् सर्वम् अन्ते वदामि। तत्पूर्वं श्रीनिवास, गतकक्षायां किं कृतम् अस्माभिः? क्षम्यताम्, नवनवतितमः श्लोकः पठितः। तेन श्लोकेन सह एकः सम्बद्धश्लोकः अपि पठितः आसीत्। अद्य त्रयः श्लोकाः सम्बद्धाः श्लोकाः त्रयः वर्तन्ते, तान् इदानीं पश्यामः। पठ्यताम् द्वितीयः। गौणान् शास्त्राविदः शूरान् लब्धलक्षान् पुनोद्भवान् सचिवान् सप्त चाट्यौ वा प्रकुर्वीत परीक्षितान् इति मनु धर्मशास्त्रम्। मौल पदच्छेदं कर्तुं शक्यते वा? क्रियतां मौल प्लस आच्छ न मौलान् इति पदं मौलान् शास्त्रविदः मौलान् छात्रविदः इति मौलान् शास्त्रविदः शास्त्रवित् इति कश्चन शब्दः अस्ति। शास्त्रं वेत्ति इति शास्त्रवित्। यः शास्त्रं जानाति वेत्ति सः शास्त्रवित् भवति। शास्त्रविदः इति वित् विधौ विदः प्रथमायां बहुवचनम्। अनन्तरं एतद् प्रथमा द्वितीयायां विदः इति द्वितीया बहुवचनमस्ति। द्वितीयायां प्रथमायां तदेव रूपं भवति शूरान् इति। सर्वत्र द्वितीया बहुवचनं तत्र प्रचलति। कुल प्लस उद्भवान् कुले उद्भवान् कुलोद्भवान् सचिवान् पुनः अत्रापि द्वितीया बहुवचनं वर्तते सचिवान् सप्त सचिवान् च अष्टौ सवर्ण वा सप्त वा अष्टौ वा इति वदन्तु। प्रकुर्वीत नियोजयेत् परीक्षितान् सुपरीक्षितान् अमात्यान् सप्त वा अष्टौ वा तत्र नियोजयेत् राजा इति। कीदृशान् पुरुषान् अमात्यरूपेण तत्र कीदृशः पुरुषः अथवा कीदृशाः पुरुषाः अमात्यरूपेण तत्र नियोक्तव्याः नियोक्तुं योग्याः भवन्ति तेषां विषये अत्र वर्णनम्। मौलान् मौल नाम हेरिडिटरि पूर्वकालतः ये राज्ये कार्यं कुर्वन्तः सन्ति तादृश तेषाम् अपत्यानि मौल हेरिडिटरि मिनिस्टर्स् परम्परागतेन ये तत्र राजा राज्ये कार्यं कुर्वन्तः सन्ति न तत्र मन्त्रिणः केचित् नियुक्ताः भवन्ति परन्तु केचित् मन्त्रिणः परम्परागताः भवन्ति
तेषां पितरः तेषां पितरः प्रपयः एवं रूपेण तत्र सायं कर्म कुर्वन्ति तादृशाः मन्त्रिणः सचिवाः मौलाः इति कथ्यन्ते हेरिडिटरी मिनिस्टर्स क्षम्यताम् पुनः कीदृशान् शास्त्रविदः ये तत्र मन्त्रिणः वर्तन्ते ये सचिवाः तत्र वर्तन्ते ते शास्त्रं जानन्तु इति ज्ञातवन्तः भवेत् तादृशान् शास्त्रं पठितवतः शास्त्रविदः शास्त्रविद्वान् विदुषः पुनः शूरान् ते सचिवाः शूराः अपि भवेयुः शूरान् शास्त्रविदः मौलान् लब्ध किं लक्ष्यान् लब्धानि लक्ष्यानि यैः ये सचिवाः येषां लक्ष्यानि पूर्वमेव लब्धानि सन्ति प्राप्तानि सन्ति अधिगतानि सन्ति दोस् मिनिस्टर्स् हु हाव् आलरेडी अचीव्ड् देर् टार्गेट्स् गोल्स् इन् लैफ् लक्ष्य लब्धलक्ष्यान् लब्धानि लक्ष्यानि यैः सचिवैः ते तादृशान् सचिवान् लब्धलक्ष्यान् नाम दोस् टैप् आफ् मिनिस्टर्स् हु हाव् आलरेडी रियलैज्ड् देर् टार्गेट्स् हु हाव् अचीव्ड् देर् गोल्स् इन् लैफ् जीवने लक्ष्यं भवति यानि यानि लक्ष्यानि तत्र भवन्ति तानि सर्वाण्यपि अधिगतानि प्राप्तानि यैः तादृशानेव सचिवान् तत्र प्रकुर्वीत नाम नियोजयेत् इति सो दोस् मिनिस्टर्स् हु हाव् अचीव्ड् देर् गोल्स् ऑब्जेक्ट्स् इन् लैफ् देन् कुलोद्भवान् कुले उद्भवान् राजकुले उद्भवान् उन्नतकुले उद्भवान् बोर्न् इन् ए नोबल् फ्यामिलि उद्भवान् जातान् उद्भवान् नाम जातान् जन्मलब् येषां भवति तान् सचिवान् पुनः सचिवान् एतादृशान् उपरि वर्णितान् सचिवान् सप्त वा अष्टौ वा केवलं सप्त वा अष्टौ वा परीक्षितान् पुनः परीक्षितान् अत्र वर्णिताः गुणाः तत्र स्युः एव तेषां सचिवेषु अवश्यं भवेयुः परन्तु गुणाः गुणेषु सत्सु अपि इवन् वेन् दि क्वालिटीस् आर् देर् परीक्षा तत्र स्यात् परीक्ष्यानन्तरमेव तान् तत्र प्रकुर्वीत नाम नियोजयेत् राजा परीक्षितान् एतादृशान् एतादृशैः गुणैः स्थितान् सचिवान् राज्ये नियोजयेत् मन्त्रिपदव्याम् अथवा सचिवपदव्यां नियोजयेत् प्रकुर्वीत नाम नियोजयेत् सो हौ मेनि मिनिस्टर्स् शुड् बि देर् सेवेन् आर् एय्ट् वित् दीस् क्वालिटीस् श्लोकार्थः इदानीं ज्ञातः खलु मौलान् शास्त्रविदः शूरान् सर्वत्र द्वितीया बहुवचनं प्रचलति मौलान् शास्त्रविदः शूरान् लब्धलक्ष्यान् कुलोद्भवान् सचिवान् परीक्षितान् सचिवान् सप्त वा अष्ट वा सुपरीक्षा तत्र नियोजनं भवेत् इति नियुक्तिः भवेत् इति अन्यः श्लोकः अपि मनु स्मृतितः अस्ति श्रीनिवास पठ्यताम् निवर्तेतास्य यावद्भिरिति कर्तव्यता दुर्भिः तावतो तन्द्रितात्
तंद्रितान दक्षा तावत तावतो तंद्रितान दक्षा तावतो तंद्रितान दक्षान प्रकुर्वीत विचक्षणान। तत्र प्रकुर्वीत इति क्रियापदं समानम् अत्रापि प्रयुक्तमस्ति। प्रकुर्वीत नाम नियोजयेत् इति। पुनः मनुः अभिप्रैति निवर्तेत सन्धि तत्र पदच्छेदम् अस्य यावद्भिः इति कर्तव्यता इति एकं पदमस्ति। इति कर्तव्यता नृभिः तावतः अतन्द्रितान् अतन्द्रितान् दक्षान् प्रकुर्वीत विचक्षणान् विचक्षणान् अतन्द्रितान् दक्षान् प्रकुर्वीत विचक्षणान् मन्त्री तत्र सचिवान् पुनः अतन्द्रितान् सचिवान् पुनः कीदृशान् दक्षान् सचिवान् प्रकुर्वीत। राजा स्वराज्ये कीदृशान् पुरुषान् मन्त्रिपदव्यां नियोजयेत्। इतः पूर्वं श्लोके अपि तत्र वर्णनमस्ति, अत्रापि वर्णनमस्ति। निवर्तेत कुर्वीत इति, निवर्तेत शुड् डू द जॉब। अस्य राज्ञः अंडरस्टूड यावद्भिः इति कर्तव्यता नृभिः। यावद्भिः नृभिः निवर्तेत एज मेनी पर्सन्स एज ड्यू एज द ड्यू परफॉर्मेंस ऑफ हिज बिजनेस रिक्वायर्स एज मेनी पर्सन्स एज आर रिक्वायर्ड फॉर द रनिंग ऑफ द एडमिनिस्ट्रेशन। यावद्भिः नृभिः मनुष्यैः, नृशब्दस्य प्रयोग ना नरौ नरः नरं नरौ नृन् नृ नृभ्यां नृभिः नृभिः तृतीय अपवचनम् अत्र नृभिः नरैः नरशब्द यदि वयं स्वीकुर्मः नरैः इति नृभिः। यावद्भिः नृभिः इति कर्तव्यता निवर्तेत बै एस मेनी पीपल द एडमिनिस्ट्रेट एडमिन इति कर्तव्यता मीन्स दि नेसेसरी इति कर्तव्यता मीन्स एनी ऑब्लिगेशन एनी वर्क प्रॉपर नेसेसरी ड्यूटी यू कैन सी द वर्ड इट्सेल्फ इति कर्तव्यता इति मीन्स दस कर्तव्यम इति कर्तव्यम कर्तव्यस्य भावः इति कर्तव्यता दिस शुड बी डन लाइक दिस इति कर्तव्यम अंडरस्टैंड इट शुड बी डन लाइक दिस एंड दी नाउन डेरिव्ड फ्रॉम दिस इज इति कर्तव्यस्य भावः इति कर्तव्यता इट शुड समथिंग सेट पैटर्न ऑफ ऑर्डर सम ऑर्डर इट शुड बी डन लाइक दिस वी से गाइडलाइंस वी से ना गाइडलाइंस फॉर परफॉर्मिंग सो यावद्भिः नृभिः इति कर्तव्यता निवर्तेत बाय एज मेनी पीपल दिस व्हाट यू कॉल द नेसेसरी ड्यूटी कैन बी परफॉर्म्ड निवर्तेत तस्य नृपस्य राज्ञः अस्य नृपस्य राज्ञः तावतः तावतः सो मेनी यावतः तावतः। Now, how do you understand this? Yavad bihi is used here in the first line. Yavad bihi is used as visheshana pada to nrubihi. Nrubihi. Yavad bihi na with as many people the administration set necessary duty obligation can be performed. Nivarteta. यावद्भिः मनुष्यैः इति कर्तव्यता निवर्तेत विद एज मेनी पीपल दि ऑब्लिगेशन ड्यूटी कैन बी परफॉर्म्ड किंगली ड्यूटी कैन बी परफॉर्म्ड तावतः सो मेनी। नाउ यावद्भिः इज तृतीय बहुवचन तावतः इज द्वितीय बहुवचन नॉट तृतीय
यू नो यावत तावत आर यूज्ड रिलेटिवली यावत दत्तम तावत भुक्तम वी हैव सीन यावत दत्तम तावत भुक्तम एज मच वाज गिवन सो मच वाज ईटन यावत वित्तोपार्जन सक्तः तावन निज परिवारो रक्तः पश्चात जीवति जर्जर देहे वार्ताम न पृच्छति वार्ताम कोऽपि न पृच्छति गेहे इति गोविंद भज गोविंद स्तोत्रम तत्र यावत तावत यावत वित्त उपार्जन सक्तः मनुष्यः तावदेव निज परिवारः तस्मिन् रक्तः भवति एवं यावत् भी इति तृतीय बहुवचने अस्ति तावतः इति द्वितीय बहुवचने सो दिस इज डिराइवेबल डिपेंडिंग ऑन द जेंडर लाइक एडजेक्टिव यू यूज यावान लाभः यावती समस्या यावत् कष्टम सो गेटिंग द यूसेज आई एम गिविंग इन थ्री लिंगस यावान लाभः एज मच प्रॉफिट यावती समस्या एज मच प्रॉब्लम यावत कष्टम एज मच और यावत एनीथिंग नष्टम व्हाट एवर इट इज सो दिस गोज यावान यावंतौ यावंतः यावंतम यावंतौ यावतः सिमिलरली तावान तावंतौ तावंतः तावतः इन द्वितीय बहुवचन तावतः अतंद्रितान सो मेनी अतंद्रितान न तंद्रितान न तंद्रितान तंद्रिता तत्र लेजी अतंद्रितान तंद्रा इति तत्र इतः पूर्वं पठितं तंद्रा अतंद्रा अतंद्रितान नॉट बीइंग लेजी एक्टिव न तंद्रितान तंद्रा रहितान अतंद्रितान आलस्यम तंद्रा नाम आलस्यम लेजीनेस ओके देन नेक्स्ट व्हाट इज दैट तावतः अतंद्रितान दक्षान समर्थान दक्ष केपेबल दक्षान समर्थान पुनः कीदृशान विचक्षणान वेरी क्लेवर विचक्षण क्लेवर मेन बुद्धिमतः इति विचक्षणान बुद्धिमतः एतादृशान तावतः विचक्षणः अतंद्रितान दक्षान तावतः प्रकुर्वीत ही शुड अपॉइंट किंग शुड अपॉइंट एज मेनी as are required but they should have these qualities they should not be lazy they should be capable they should be very smart clever such people so the total meaning goes as many persons as are required for the performance of this set pattern business of kingly business so many skillful clever and people who are free from laziness the king can appoint let the king can appoint so sachiva that is kavatah atandritan dakshan vichakshanan tatra sachivan prakurvita he should he can appoint so I think in the above shloka the difference is saptava astava sachivan he said Seven or eight ministers of this quality should be appointed. Here he says, you appoint, but number is not given. That is the only difference. Ekam vakyam shukranitaha Srinivas. Devshakala pravijnata khyamatya. Khyamatya iti katyate. So, shukraniti, deshakala pravijnata. Deshasya cha kalasya cha Pravignata, prakrustena yaha vijanati, the knower of the time and the place, one who knows the time and the place, he amatyaha yanasandhehe yanasandhina saha visarga lopaha yansandhi, yansandhina, yanadesha sandhina, so he
अमात्यः इति उच्यते कथ्यते नाम उच्यते. हु इज कॉल्ड एन अमात्य, हु इज कॉल्ड अ मिनिस्टर, वन हु नोज वेरी वेल द देश द प्लेस एंड द टाइम प्रॉपर प्लेस एंड वन हु कैन नो व्हाट इज द प्रॉपर प्लेस एंड व्हाट इज द प्रॉपर टाइम. देश काल प्रविज्ञाता प्रकृष्टेन जानाति विशेषेन जानाति. One who knows the proper time and place, he can only, he is only called the minister, not otherwise. Some quotation there, yes, and then next Shukraniti. Hyadhikare niyojaye adhikara madam pitva pura पुनश्चिरम् शुक्रनीति. गत तत्र कश्चन मया उक्तम् एकं वाक्यम् अस्ति खलु गतकक्षायां, कुतः स्वीकृतं न जानामि इति मया न दृष्टं तत्र मनुधर्मशास्त्रादेव स्वीकृतम् एकं वाक्यम् आसीत् गतकक्षायां वा पूर्वम्. दाराधीनस्तता स्वर्गः इति तत्र मूलं न दत्तम् इति उक्तं मया, तत् न सत्यं. मूलं दत्तमस्ति, न मया न दृष्टमासीत् तत्र कश्चन प्रमादः सञ्जातः मनुधर्मशास्त्रादेव गतकक्षायामेव. एकमेव वाक्यमस्ति तत्र, दाराधीनस्तता स्वर्गः इति वाक्यं मनुधर्मशास्त्रादेव. इदानीम् अधिकारे पदच्छेदम् अधिकारे क्षमं दृष्ट्वा हि अधिकारे नियोजयेत् अधिकारमदं पीत्वा को कः कः न मुह्येत् पुनः चिरम्. सो वेरी फ्यू संधिस् आर् देर्. हि प्लस् अधिकारे प्रथम पंक्तौ, देन सेकंड लाइन कह बिकम्स को, पुनः प्लस चिरम पुनश्चिरम इति. सो कह अत्र अधिकारे क्षमं दृष्ट्वा, अधिकारे नियोजये, तत्र अधिकार शब्दः द्विवारं प्रयुक्तः अस्ति अत्र. अधिकारे इति सप्तम्याम्, अधिकारे पुनः अधिकारे, अधिकारे क्षमं दृष्ट्वा. अधिकारे नाम राज्याधिकारे, राज्य अधिकारे क्षमं, क्षमं नाम समर्थं दृष्ट्वा. यः सचिवः समर्थः भवति राज्यप्रचालने, राज्य अधिकारे यः समर्थः भवति तादृशं समर्थं अधिकारिणम् अथवा सचिवम्. सचिवस्य क्षमता तत्र भवेत्. कस्मिन् क्षमता? राज्य अधिकारे. यदि यस्य कस्यापि सचिवस्य अधिकारक्षमता अस्ति तादृश, तस्य अधिकारक्षमतां दृष्ट्वा, क्षमं दृष्ट्वा नाम अधिकारसामर्थ्यं दृष्ट्वा. कस्य? सचिवस्य. सचिवस्य अधिकारसामर्थ्यम् अस्ति चेत् तद् दृष्ट्वा, तं दृष्ट्वा पुनः अधिकारे नियोजयेत्. तं तादृशं सचिवं मन्त्रिणम् अधिकारे नियोजयेत्. Seeing the capability in the administration of the king, first off, adhikare kshamam drushtva. Kshamam drushtva nama tatra naipunyam drushtva. Adhikare naipunyam drushtva sachivasya, yasya kasyapi. Seeing the capability of administration, adhikare niyojayet. You should put him in, appoint him in the kingdom. You empower him. So one should be first
seen, observed whether that fellow has got the capacity to govern. Seeing the capacity of governance, a person should be appointed in government. That is what the second half says. Adhikare niyojayet. Kim drushtva? Shamam. Kutra? Adhikare. So that is, first adhikara refers to administration, power, and the next one of course is appointment. Then come to the next line. Adhikara madam pitva. You know, people coming to power. Adhikara madam. Adhikare ye vartamanaha bhavanti tesham kaschana madaha agachati. Sa madaha atra adhikara madaha iti uchyati. Madanama garvaha. Adhikarena prabhutvena garvaha utpadyati. Sanjayate eva. Adhikarishu garvaha bhavati madaha bhavati. Kimartam bhavati adhikara asti kalu. Prabhutvam, adhikarahana prabhutvam. Asmabhi maya bahuvaram tatra. Patita hasyat kasana. Yavanam dhanasampattihi prabhutvam avivekata iti. Kasana. Kinchit subhashitam asti. So maduram subhashitam. Yavanam dhanasampattihi prabhutvam avivekata. Ekaikamapi anarthaya. Yavvanam ekameva anarthaya sampadyate. Alam, anarthaya alam. Yavvanam dhanasampattihi. Yadi dhanasya adhika sampattihi kasyachit purushasya samipe bhavati tadapi anarthaya alam. Nashaya alam bhavati. Prabhutvam. Yadi kasyachit purushasya samipe adhikam prabhutvam asti tarhi nashaya. Anarthaya, anarthan anetum sopi alam, tadapi alam bhavati. Punaha avivekata, yadi tatra kubuddhihi asti, vivekata nasti, tarhi sapi anarthaya bhavati. Yadi ekasmin purushe etani chatvari upalabhyanti, yavvanamasti. Prabhutvamasti, dharasampattirasti, avivekata api asti tatra, yadi ekasmin purushe eva kim vaktavyam, kim vaktum shikyati, tatra sarvanashaya eva bhavati. Ataha evam adhikara madam pitva sachivaha yena samartaha bhavanti. Adhikare na samartaha yadi bhavanti, tadrushaha yadi niyuktaha bhavanti, prabhutve tatra adhikare niyuktaha bhavanti, tarhi te kim kurvanti adhikara madam pitva, adhikara garvam pitva, kona muhyet, who will not be deluded by drinking the arrogance of power, adhikara madam pitva kahana muhyet, who will not be confused, who will not be bewildered or confused and misguided. No, muhyet punaha chiram, for a long time. So the idea is first test him whether he is capable of doing the administration, only then appoint him. That means in the probation, that is why probation is required for any administrator, even for the ministers. Give him some time to perform. If his performance is found to be good, then he should be kept, otherwise he should be sacked. Probation time is there for even all services. Yes. We have civil services. So that is it. Yes? Moha means he will be arrogant, moha to be foolish. So many meanings are there. Moha. Muhyati. Muhyati is then a moha, to be foolish, to be confused, to be confounded. So adhikara madha clouds your mind. It clouds you. It totally confuses you. You become foolish.
पुनः चिरम दैट इज पुनः हैज नो जस्ट यूज अव्यय चिरम इज ऑल्सो अव्यय अधिकार मदम पीत्वा कोन मुह्येत पुनश्चिरम हू विल नॉट फॉर लॉन्ग विच पर्सन विल नॉट गेट deluded by drinking the power of arrogance of power. So here Srinivas niyojayet lang vidiling prayoga chiram and punaha avyaya na is avyaya pitva is avyaya muha dhatu is muhyati that is chaturthagana etc. Dushtva is an avyaya. Now this word kshamam is used as an adjective here. Kshamam sachivam. Samartham sachivam. Capable, fit, able. Seeing the person being able, he should be appointed him. Adhikara. Adhikare niyojayet. Kshamam adhikare kshamam drishtva adhikare niyojayet. So when is it possible? Not before appointment, not after appointment, only before appointment. So before appointment of the ministers, the king should see whether that fellow is capable or not. Otherwise, if you straight away appoint him, the second line applies. Adhikara madam pitva kona muhyeta sarvada sada, that is. So, Sukraniti is very straight and good messages are there. And the antimam slokam, idanim vayam viduraniti shatakasya, antimam slokam pathamaha, dharmam na jakhyatiti. Yeah, patyatam. Vidam chatvam sarva param bravihi punyam padam tat. महाविशिष्टम् न जातु कामान्न भयान्न लोभात् धर्मं जख्या जीवितस्यापि हेतोः इदं च त्वां सर्वपरं ब्रवीमि पुण्यं पदं तात महाविशिष्टम् न जातु कामान् न भयात् न लोभात् धर्मं जख्यात् जीवितस्य अपि हेतोः अन्वयार्थ हे तात इदं सर्वपरं पुण्यं महाविशिष्टं पदं त्वां ब्रवीमि न कामात् न भयात् न लोभात् न जातु जीवितस्य अपि हेतोः धर्मं जख्यात् The second half is famous, mostly. The second half of the poem. Na jātu kāmān bhayānna lobhā dharvam jakhyā jīvitasyāpi hetoho. This is very popular, the other one. So, he tāta, O my brother or dear brother, Dhritarāṣṭra, idam sarva param, sarvasmāt param, most important. अत्यंतम विशिष्टम सर्वपरम पुण्यम दिस व्हाट आई एम गोइंग टू टेल यू इज द मोस्ट इम्पोर्टेंट पुण्य मेरिट महाविशिष्टम पदम एंड इट इज गोइंग टू बी महाविशिष्टम पदम एंड इट इज वेरी स्पेशल मोस्ट स्पेशल महाविशिष्टम नाउ व्हाट आई एम गोइंग टू टेल यू इज मोस्ट इम्पोर्टेंट एंड मोस्ट Special, that is what he says. The system, Tvam Bravimi, Padam Tvam Bravimi, Tubhyam Tvadartham Bravimi, Vadami, Kathayami, Brudatu, Bravimi, Bruvaha, Brumaha. Bru is most frequently used. Bruyat, Satyam Bruyat, Priyam Bruyat, like that. Bravimi, Uttama Purushe, Bravimi, Bruvaha, Brumaha. त्वाम ब्रवीमि किम ब्रवीमि सर्वपरम पुण्यम महाविशिष्टम पदम ब्रवीमि किमिति न
कामात न भयात नाइदर ड्यू टू एनी डिजायर न भयात नॉर ड्यू टू एनी फियर डिजायर और फियर न लोभात नॉर ड्यू टू एनी लोभ ग्रीड न जातु नेवर जातु इज ऑल्सो एन अव्यय यूज्ड समटाइम्स ओनली टू एम्फैटिक वे टू फिल द गैप इन द मीटर एटसेट्रा न जातु कामः कामानाम उपभोगी न शम्यति सेम विदुर नीति एंड एल्सवेयर इज न जातु कामः कामानाम उपभोगेन शम्यति नेवर इज योर डिजायर सैटिस्फाइड बाय एंजॉयिंग द डिजायर्स हविषा कृष्णवर्त्मेव भूयेवापि वर्धते इट इज लाइक पोरिंग घी इन टू द फायर ऑल द मोर इट ब्लेजेस एंड ब्लेजेस सो दट इज न जातु न लोभात न जातु जीवितस्य नेवर न जातु जीवितस्यापि हेतो नॉट इवन एट द कॉस्ट ऑफ लूजिंग वन्स लाइफ व्हाट हेतो धर्मम जह्यात न जय धर्मम न जह्यात मानवः मनुष्यः राजा वा धर्मम न त्यजेत जीवितस्यापि हेतो इवन फॉर द सेक ऑफ एट द कॉस्ट ऑफ लूजिंग योर लाइफ Neither for any desire, nor for any fear, nor for any greed, nor for even your life also. Even if you die for keeping up dharma, you should die. So final, this may not be final in the, I have the Vidura Niti here, and the final sloka may not be this. No, it is not that. But in our study here, This is the Shatatamaha Sloka Hakalu. So, Idanim Evam Vadati Bhavartam Pasha. Vidunaha Dhritarashtam Vadati Punyam Uttamam Punyam Uttamam Ati Visishtam Vishayam Bravimi Shrunot. So, he says, He Brataha, He Tata Punyam Uttamam Pious and the best. अति विशिष्टम एकम वन वेरी स्पेशल थिंग विषयम ब्रवीमि अहम कथयामि विषयम श्रुणोतु कृपया श्रुणोतु कामेन भयेन लोभेन वा प्रेरितः जीवितार्थमपि कदापि धर्मं न त्याज्याव न त्याज्यमिति त्याज्यमिति सो कामेन विद ऑलरेडी कामतः भयेन वा कामात् भयात् Here, Tritiya is used. Lobhenava, Preritaha. Man being influenced, prompted. Preritaha means prompted either by Kama or by Bhaya or by Lobha. Being prompted. Jivitarthamapi, even for the sake of living also. Dharmam kadapi, dharmam na tyajyam. Never dharma is to be abandoned. त्याज्यम इति वर्तते खलु न त्यक्तव्यम इति न त्यक्तव्यम धर्मम न जीवितार्थमपि कदापि धर्मम न त्यजेत इज बेटर धर्मम न त्यजेत लाइक वी हैव जह्यात त्यजेत न त्याज्यम धर्म न त्याज्य इट शुड बी धर्म न त्याज्य धर्म शुड नॉट बी गिवन अप धर्मम न त्याज्यम न त्याज्यम इज नॉट दैट काइंड धर्म शब्द इज पुल्लिंग धर्म न त्याज्य शुड नॉट बी अबंडेंट धर्मम न त्यजेत त्यजेत इट शुड बी त्याज्यम एनीवे न त्यजेत बिकॉज यू सी द मूल धातु जह्यात त्यजेत त्यजेत विदिलिंग शुड बी देयर त्याज्यम इज नॉट दिस थिंग सो दैट इज इट एनी वर्ड देयर ऑफ स्पेशल नोटिस
Yeah, we have to go to that. Leave it. So, Sambandha Slokaha, Ekaha, Dvau, Trayaha, only Trayaha. Yes. Yeah, Astut. Chala Lakshmihi Chalaha Pranas Chalam Jeevita Yavvanam Chala Chaleta Samsari Dharma Ekohi Nischalaha. पदच्छेदम चला लक्ष्मी चलाह प्राणह चलम जीवित यवनम चला अचले च संसारे धर्मह एकह ही निश्चय. दिस इज आल्सो वेरी पॉपुलर, वेरी पॉपुलर श्लोक. यू मस्ट हैव हर्ड आल्सो. चला लक्ष्मी, लक्ष्मी शब्द प्रथमायाम अस्ति, तत्र एकवचने विसर्ग सहित भवति शब्द. चला, चला इति विशेषण पदम. का चला? लक्ष्मी ही चला अस्ति. वेल्थ इज फिकल. प्राणाः चलाः, चलाः प्राणाः, प्राणाः अपि चलाः, प्राणाः अपि चञ्चलाः. चला गया. जीवित यवनम च चलम, जीवितम चलम यवनम च चलम. तरी निश्चलः किम, निश्चलम किम, चले चला चल संसारे धर्म एकः निश्चलः. सर्वम चलमस्ति, सर्वमपि चलति, गच्छति काले, काल गर्भे गच्छति. कालो न यातः वयमेव याताः, भोगान भुक्ता वयमेव भुक्ताः. भर्तृहरि. भोगाः न भुक्ताः, एंजॉयमेंट्स आर नॉट एंजॉयड, वी आर एंजॉयड. कालः न यातः, टाइम हैज नॉट गॉन, वी आर गोइंग इनटू द वूम ऑफ टाइम. कालः अनंतः, वयम अंतवन्तः. वयम अंतवन्तः, अस्माकं अंतः वर्तते. अंतवत्तु फलम एषाम अत्यल्प मेधसाम. दैट इज देन. सो दैट इज द थिंग हियर. चल अचले च संसारे. कीदृशे संसारे? अयम संसारः कीदृशः अस्ति? चलाचलः अस्ति. चलः अस्ति, अचलः अस्ति. धर्मः एकः ही निश्चलः. सो ओनली धर्म इज परमानेंट. धर्मः एकः सनातनः, वयम् न सनातनः. धर्मः निश्चलः नाम दृढः, स्थिरः. सर्वे तत्र चञ्चलाः. भवन्ति यान्ति, सन्ति पुनः यान्ति. वेरि सिंपल. जीवितं चलम्, यवनं चलम्, प्राणाः चलाः, लक्ष्मी ही चल. यू कैन सी द यूसेज ऑफ द चला एडजेक्टिव. विथ स्त्रीलिंग इट इज चला, विथ नपुंसक इट इज चलम, चलम चलम, एंड पुल्लिंग इट बिकम चल निश्चल. धर्म इज पुल्लिंग. धर्म एक निश्चल. या यवनम जीवनम चित्तम छाया लक्ष्मीश्च स्वामितरा चंचलानि शरीरानि ज्ञात्वा धर्मरतो भवेत्. शुक्रनीति पदच्छेद इज ओनली वन आर टू. यू कैन डू दैट. यवनम जीवितम, जीवनम वित्तम छाया लक्ष्मीः च स्वामिता चंचलानि षट् षट् षड् एतानि षड् एतानि ज्ञात्वा धर्मरतः. सो षट् एतानि षड् एतानि धर्म रतः भवेत. आई थिंक वेरी सिंपल. यवनम जस्ट लाइक वी कोटेड, यवनम धन संपत्ति ही लाइक दैट. जीवनम चित्तम, एते त्रयः शब्दाः, एतानि त्रीणि पदानि अपि नपुंसकलिंगे सन्ति. यवनमिति नपुंसक पदम, जीवनमिति नपुंसक पदम, पुनः चित्तमिति अपि नपुंसक पदम.
छाया इति स्त्रीलिंग, लक्ष्मी इति स्त्रीलिंग, लक्ष्मी लक्ष्मी इज अवेलेबल इन द फर्स्ट श्लोक, चला लक्ष्मी, लक्ष्मी टेक्स विसर्ग इन द प्रथमा प्रथमा एकवचन लक्ष्मी च स्वामिता स्वामिता स्वामिनः भावः प्रभुत्वं ईशित्वं लॉर्डशिप इंद्रता प्रभुत्वं स्वामिता लॉर्डशिप ओनरशिप च चंचलानि षट् एतानि एतानि षट् चंचलानि कानि कानि चंचलानि यवनम चंचलम जीवनम चंचलम वित्तम चित्तम चित्तम यत्र वित्तम अपि चंचलम अस्ति चित्तम वित्तम छाया चंचला लक्ष्मी चला चंचला स्वामिता चंचला चला स्वामिता अपि प्रभुत् सी इदानीं वयं डेमोक्रेसी मध्ये पश्यामः पञ्चवर्षान् यावत् तत्र एकं प्रभुत्वं भवति पञ्चवर्षानन्तरम् अन्यत् प्रभुत्वम् आगच्छति सो तत्र स्वामिता चञ्चला एव प्रभुत्वमपि चञ्चलं भवति न स्थायी भवति तत्र पुनः चञ्चलानि षट् एतानि एतानि षट् चञ्चलानि ज्ञात्वा एतानि षट् चञ्चलानि सन्ति इति ज्ञात्वा इति अवधार्य धर्मरतः पुरुषः धर्मरतः भवेत् मानवः धर्मे रतः भवेत् धर्मे रतः भवेत् धर्मे मग्नः भवेत् धर्मे आसक्तः भवेत् धर्मासक्तः भवेत् ही शुड बी इंटरेस्टेड ही शुड टेक इंटरेस्ट ही शुड बी इंटरेस्टेड ओनली इन धर्म बिकॉज ऑल दीज थिंग्स आर चंचलस नॉन परमानेंट थिंग्स See, the whole problem with our life is that we are thinking all the time that we are going to live forever. Kimascharyam, in the same Mahabharata, we come across Vidurani, that Yaksha Prashnas. So, Yaksha asks wonderfully, Kim Ascharyam, what is the wonderful thing in this world? You know the answer, na? Ahanyahani bhutani gacchanti yamalayam. Small question invokes so big answer from Dharmaraja. Kim Ascharyam? What is wonder? Ahanyahani, ahani, ahani. Daily, pratidinam. Ahani, ahani, iti avyam. Ahanyahani, pratidinam, dine, dine. Bhutani, gacchanti, yamalayam. Pratidinam, janaha, tatra, maranam, gacchanti, mriyanti. यमालयं गच्छन्ति च शेषाः जनाः ये शेषाः वर्तन्ते ये यानि यानि भूतानि शेषानि वर्तन्ते ये जनाः शेषाः वर्तन्ते ते किं चिन्तयन्ति शेषाः स्थावरम् इच्छन्ति तेन मर्तुम् इच्छन्ति म्रिय तत्र म्रियमानान् पश्यन्नपि जीवितः पुरुषः जीवन् पुरुषः अहं न मर्तुमिच्छामि अहं तु सदैव अत्रैव तिष्ठामि सो वी डोंट टेक अ लेसन सीइंग अ मैन सो एवरीडे पीपल आर डेइंग ऑल ओवर द वर्ल्ड नॉट ओनली इन इंडिया विथ सम बॉम्ब कार बॉम्ब दिस एक्सीडेंट दैट एक्सीडेंट सो मेनी cases of reports of death we come across every day ahanyahani bhutani gacchanti yamalayam seshaah sthavaram icchanti they want permanence kim aascharyam atah param then dharmaraja says what more wonderful thing is than this that people are foolish they think they are going to live forever so that is the same thing here Srinivas सो षडेतानि ज्ञात्वा चञ्चलानि इति ज्ञात्वा बुद्धिमान् पुरुषः धर्मरतः भवेत् इति छाया इज देयर ओ आई डिड नॉट गो टू दैट वन टू थ्री फोर फाइव सिक्स
Oh, I did not. I actually look at that. What I sometimes we miss so. Ah, chaya is our own chaya, swachaya. Our shadow is also fickle, na? Our own purushasya chaya evatra. You stand, Srinivas, your chaya is there, na? Shadow is also, it goes, na? It keeps on moving if you stand. That is it. Chala, chaya api. Manavasya sviya chaya api chala bhavati. Your own shadow is moving, chala. That's it. This is the last one rightly put here, Srinivas. I have told you sometime back in some class. This is the last poem of Mahabharata itself, not Vidura-niti. Vidura-niti comes in the Udyoga Parva of Mahabharata. Whereas this poem, that last Sambaddha Sloka we are going to read, I have told in some class, I don't know which class it is. This is the last poem, Ayam Slokaha, Mahabharatasya Mahagrantasya Antimaha Slokaha. Maharshi Vyasena Tatra Uktaha. And here the writer Vyasa, Veda Vyasa is crying. He is crying why people don't follow Dharma. Wonderful poem, read it. That is why you see Mahabharata Svargarohana Parva. That is the last parva in the 18 parvas, Mahabharata, Srinivas. Not only Svargarohana, this is the last, at the end. Yeah, read. Urdhva Bhakur, Bhakur Viromyesha, Nacha Kaschit Chonoti Me, Dharma Gathascha Kamascha, Sakimattham Na Sevyate. Now, Padacheda, if you can. Urdhva bahuhu tatra urdhva bahuhu vi raumi. I will write this. This is the last poem. Sandhi Cheda will do. Plus Viraumi. What is the next? Naiva Kaschit, na? Nascha. There is Patantara. Naiva Kaschit also is there. There is no Sandhi there. Naiva is there. Naiva Kaschit Srunoti Mamiti. Nacha Kaschit. Kaha plus chit. This is of course. Shrunoti. Yesha. Shrunoti. Me is there. But yeah, okay. Dharmat. Dharmat artaha. Artaha cha. Then? There is one, the poem I remember is different, slightly. Naiva kaschit srunoti maam, srunoti. Me, maam is also, in the place of me, maam is there. Naiva kaschit srunoti maam, kaschit srunoti maam, maam na srunoti, me. Dharmat artaha cha, kamasya is there na, Srinivas. Let us break that also. Kamaha cha. You have not told this. Kamahacha. Now, before that, there is this verb you have to look, Srinivas. What is the verb here?
विरौमि रु देयर इज ए धातु कश्चन धातु वर्तते रु इति रु क्रंदने इन क्रईंग रौमि रोचन नो नो दिस इज अदादिगण रौमि रुवः रुमः अहम रौमि आई एम क्रईंग आवाम रुवः वी बोथ आर क्रईंग वयम रुमः वी आर क्रईंग रौति मीन्स ही इज क्रईंग रुदंति देन यू गेट रुतः रुदंति रुदंति रौति रुतः रुदंति सो वी रौमि विशेषेन रौमि आई एम क्रईंग लौडली व्यास इज सेइंग दिस लास्ट पोयम इज सेड दिस इज द लास्ट पोयम ऑफ द महाभारत ऊर्ध्व बाहु बाहु ऊर्ध्व बाहु ऊर्ध्व बाहु यस्य सः वन हूज आर्म्स आर लिफ्टेड दैट मीन्स आई एम क्रईंग एट द पिच ऑफ माय वॉइस लिफ्टिंग माय हैंड्स ऊर्ध्व बाहु भूत्वा अहम क्रंदामि शोचामि रौमि विशेष विरौमि अहम आई एम क्रईंग एट दि वॉट यू से दि पिच ऑफ माई वॉइस लौडली आई एम क्रईंग लौड लौड लिफ्टिंग माई हैंड्स नो वेन समथिंग ग्रेट सम शॉक इज देयर पीपल बिगिन शाउटिंग लिफ्टिंग देयर हैंड्स सो हियर व्यास इज लिफ्टिंग हिज हैंड्स विथ हैविंग लिफ्टेड हिज हैंड्स इज क्रईंग लौडली What is he crying for? And what is that crying here? Dharmat arthaha. Dharmat kamaha. Dharmat arthaha sambhavati. Dharmat kamaha sambhavati. Dharmat kamaha sambhavati. Arthaha cha sambhavati. Arthakamau dharmat sambhavataha. Jayate. किमर्थम स धर्म न सेव्यते मनुष्य इति अहम विरौमि आई एम क्राइंग एट द टॉप ऑफ माय वॉइस यस किमर्थम जनाः धर्मम न आचरन्ति यदि जनाः सर्वे धर्मम आचरन्ति तर्हि कामः स्वयमेव आगच्छति अर्थः अपि स्वयमेव धर्मात् आगच्छति धर्मात् कामः आगच्छति धर्मात् अर्थः अपि संभवति स धर्मः किं न सेव्यते किमर्थं न सेव्यते किमर्थं न पाल्यते न आचर्यते जनैः वाई इज दट धर्म नॉट फॉलोड बाय पीपल सो टू से ओ पीपल प्लीज फॉलो धर्म फ्रॉम धर्म यू गेट मनी फ्रॉम धर्म यू गेट एंजॉयमेंट एवरीथिंग इज रूटेड इन धर्म फॉलो योर धर्म एंड नोबडी इज दट इज द फाइनल So what is the final upadesha of Vyasa? Vyasasya upadesha, antima upadesha. Dharma sarvaihi manavaihi acharitavyaha. Dharma deva kamaha. Dharma deva artaha bhavati. Tadrushaha dharma sarvaihi manavaihi palaniyaha. Paripalaniyaha. Iti aham viraumi. So this viraumi is a special verb you can say. Ru to cry. From which... रौति इति रावणः आई टोल्ड यू रावणम रावण एटसेट्रा कम्स दैट व्हेन द कॉन्टेक्स्ट कम्स विल गुड सो रौति रुतः रुदन्ति रौमि रुवः रुमः रुमः सो एतावता श्लोकेन अस्माकं विदुर नीति शतकं समाप्तं भवति केवलं तत्र अवशेषः अभ्यासः अस्ति विंशतितमः विंशः अभ्यासः अवशेषः अस्ति एतम् अभ्यासम् आगामिकक्षायां वयं परिपूर्णं कुर्मः तावत्पर्यन्तं शुभं भूयात्